पूर्वं वयं करणीभाजनं दृष्टवन्तः। अद्य करणीवर्गः आयाति। तर्हि अत्र उदाहरणं पश्यामः। द्विकत्रिपञ्चप्रमिताः करण्यस्तासां कृतिं त्रिद्विकसङ्ख्ययोश्च षट्पञ्चकत्रिद्विकसंमितानां पृथक् पृथक् मे कथयाशु विद्वन् अष्टादशाष्टद्विकसंमितानां कृतीकृतानां च सखे पदानि। तर्हि सा वदति वर्गः कर्तव्यः अस्ति। कासां द्विक त्रिक पञ्चक प्रमिताः करणीयाः तासां कृतिं त्रिद्विकसंख्ययोश्च षट्पञ्चक षट् पञ्चक त्रिद्विकसंमितानां पृथक् पृथक् मे कथयाशु विद्वन् अष्टादशाष्टद्विकसंमितानां अष्टादशाष्टद्विकसंमितानां कृतीकृतानां च सखे पदानि आसां कृतीकृतानां पदानि च ब्रूहीति। तर्हि अत्र वर्गः केन सूत्रेण कार्यः? अत्र कश्चन वर्गस्य सूत्रं तु नास्ति एव। तर्हि यद् अस्माभिः दृष्टमासीत् यत् गुण्यः पृथक् गुणकखण्डसमूहनिवेशे इति यत् सूत्रमासीत् तस्मिन् अव्यक्तवर्गकरणे गुणनामसुचिन्त्य इत्युक्ते अव्यक्तस्य वर्गः करणयोर्वर्गः। तर्हि तत्र इदमेव सूत्रम् उपयोक्तव्यम्। तर्हि तेन सूत्रेण साध्यते वा केन साधयितुं शक्यते? इदं वयं साप्यन्त्यवर्गो चतुर्गुणान्तनिघ्नाः इत्यादिना साधयामः। अत्र पूर्वमेव साप्य तर्हि अत्र अस्य करणे द्विकस्य वर्गः रूपद्वयं करणे त्रिकस्य वर्गः करणे द्वयं गुणितं करणे चत्वारि गुणितं करणे त्रीणि नाम करणे चतुर्गुणम्। अत्र च 8 गुणितं 5 करणे चत्वारिंशत् जात्यक्तः एषा राशिः अस्ति। अस्य वर्गः रूपत्रयं चतुर्गुणं 12 12 पञ्चकमितं करणे षष्टिः अस्य वर्गः एषा जात्यक्तः 5 आसां योगः यथा सम्भवति तथा कार्यः अत्र न सम्भवति इत्यतः न साध्यते। तर्हि अत्र रूपाः 10 करणे षष्टिः करणे चत्वारिंशत् करणे चतुर्विंशतिश्च एषा अस्य वर्गो जातः। तदा अस्य वर्गः केन साधयितुं शक्यते? अस्य वर्गः वयं खण्डपद्धत्या साधयामः। अस्य
अस्य खण्डद्वयं अस्य खण्डद्वयं नयोः द्विगुणी अभ्यतिः करणे द्विनिग्नी चतुर्निग्निति कर्तव्यम् अत्र वर्गेण वर्गं गुणयेत् भुजेत् च अतः द्वयानां वर्गः चत्वारि अतः चतुष्टयम् तच्च नयोर्वर्गेण युतम् जातं रूपपञ्चकम् अधिकं करणं चतुर्विंशतिः इदानीं अस्य वर्गः साधयामः अस्य वर्गः पुनः सापञ्चवर्गश्चतुर्गुणान्तिनिघ्नाः इत्यनेनैव षट् दत्यादितुर्वैनम् अनन्यैनं दत्तुर्वैनम् एतेनैकं चतुर्विंशतिर्गुणितम् इत्युक्ते ततः क्रणे चतुर्विंशति द्विभिर्गुणितम् एषान्तः त्यक्तः रूपपञ्चके अत्र विंशतिः त्रिभिर्गुणितं षष्टिः विंशतिः द्विभिर्गुणितं लभ्यं चत्वारिंशत् एषश्च त्यक्तः रूपं त्रयम् अनयोः चतुर्गुण आहतिः एषस्य व्यक्तः एतेषां योगे जाते 11 षोडश रूपाः द्वितीयः अङ्कः एषः सः अस्य वर्गो जातः
समस्यापि साधनीया। अस्य च साधनं द्रवि वर्गे यथासम्भवं लाघवार्थं योगः कार्यः। तत्र अष्टदिगयोः योगः इत्युक्ते करणीयश्च तदेव द्विवारं करणीयश्च तयोः पुनः योगे करणे निसुक्तम् इति योगो जातः। तदानीम् अस्य वर्गः सज्जते। एषः करणे द्विसप्तति इत्यस्य वर्गः जातः। तर्हि अधुना अग्रिमपर्याये वयम् अस्य वर्गः तु ज्ञातः, परं वर्गमूलं कथं साधनीयं तद् द्रक्ष्यामः। नमो नमः।